नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। अद्य एतावत्पर्यन्तम् अद्वैतसिद्धिग्रन्थस्य यः पाठः प्रवृत्तः तस्य संग्रहेण तद्विषये किञ्चित् निरूप्यते। एतावत्पर्यन्तं प्रतिपादितानां विषयाणां संक्षेपेण निरूपणम् इति तु न, किन्तु एतादृशस्य मिथ्यात्वानुमानप्रयोगस्य सन्दर्भः कः, उपयोगः कः, अग्रे ग्रन्थः किमर्थम् अपेक्षितः इत्यादि सामान्य विषये किञ्चित् निरूपयितुम् इच्छामि। वयं जानीमः मिथ्यात्वस्य प्रतिपादनाय श्रुतिवाक्यानि वर्तन्ते एव उपनिषत्सु इति। नेह नानास्ति किञ्चन विद्वान् नामरूपाद् विमुक्तः एकमेव अद्वितीयम् इत्यादीनि बहूनि वाक्यानि वर्तन्ते। यत्र हि द्वैतमिव भवति तदितर इतरं पश्यति इत्यादि श्रुतयोपि अनेकाः श्रुतयः द्वैतस्य मिथ्यात्वं ग्राहयन्ति। एवं श्रुतिवाक्येषु मिथ्यात्वपरेषु विद्यमानेष्वपि अनुमानं किमर्थं प्रयुज्यते इति चेत् तत्र वदन्ति श्रुत्यर्थे विवदमानं प्रति युक्त्यापि मिथ्यात्वं समर्थनीयम् इत्येतदर्थम् अनुमानप्रयोगः क्रियते इति वदन्ति। तत्र किञ्चित् आलोचनीयं, यतोहि श्रुत्यर्थे यः विवदमानः अस्ति सः अनुमानप्रयोगं श्रुत्वा सर्वम् अङ्गीकरोति इत्यस्ति वा? अस्तु, परे त्यज्यन्तां ये प्रतिवादिनः भवन्ति जेतुं प्रवृत्ताः, स्वपक्षे निश्चयवान् विपरीतपक्षे निश्चयवान् अस्ति, सः त्यज्यतां। नाम यः मिथ्यात्वं ज्ञातुम् इच्छति, शिष्यो भूत्वा ज्ञातुम् इच्छति, श्रुतिश्रवणमात्रेण मिथ्यात्वम् अङ्गीकर्तुं न प्रभवति, तस्मै इदम् अनुमानम् उपयुज्यते वा इत्येतत् सर्वम् आलोचनीयमस्ति। तत्र भाष्यकाराः नविलक्षणत्वाधिकरणे लिखन्ति, दृष्टसाम्येन च अदृष्टमर्थं समर्थयन्ती युक्तिस्तु अनुभवेन सन्निकृष्यते, विप्रकृष्यते तु श्रुतिः ऐतिह्यमात्रेण स्वार्थाभिधानात् इति। किमुक्तं?
दृष्टसाम्येन च अदृष्टम् अर्थं समर्थयन्ती युक्तिस्तु अनुभवेन सन्निकृष्यते। अनुभवेन समीपे, अनुभवस्य समीपे वर्तते युक्तिः। श्रुतिस्तु विप्रकृष्यते, दूरे अस्ति। इत्युक्ते अस्माकम् अनुभवं साक्षात् न स्पृशति इति वाक्यस्य प्रतीयमानः अर्थः। ऐतिह्यमात्रेण स्वार्थाभिधानात् श्रुतिः इदमित्थम् इति वदति, श्रुतिर्वदति तावदेव, श्रुतिर्वदतु। एवं रीत्या अस्माकं तत्र मिथ्यात्वनिश्चये इतोपि किञ्चित् सहकार्यन्तरम् अपेक्ष्यते इति प्रतीयते। केवलं वाक्यमात्रेण न अलं, किञ्चित् सहकार्यन्तरं युक्तिरपि अपेक्ष्यते, अन्यथा अनेके विषयाः बोद्धुं न शक्यन्ते इति अस्ति। अस्तु, तदर्थं युक्तिः वक्तव्या, परन्तु युक्तिस्तु उक्ता। इदानीं युक्तिरुक्ता, पक्षो निरूपितः, साध्यं निरूपितं, साध्यस्य अनेकानि स्वरूपाणि चिन्तितानि, हेतुश्च निरूपितः। सर्वमेतत् श्रुत्वा अपि मिथ्यात्वविषये तथा प्रतिपत्तिः हृदये आगता वा इति विचार्यमाणे बहूनां न तथा विशेषः कोऽपि दृश्यते। श्रुतिश्रवणमात्रेण यावद् अवगतम् अथवा यावत् हृदयं स्वीकरोति मिथ्यात्वसिद्धान्तं, तदपेक्षया इदानीम् अनुमानश्रवणेनापि कश्चित् विशेषः आयातो वा इति स्वहृदये परीक्ष्यमाणे तथा किमपि विशेषो न दृश्यते इत्येव भूयांसो वदेयुः। तर्हि व्यर्थम् अनुमानम् इति चेत्, इति एवं ये चिन्तयन्ति तेषां कृते अयम् उपन्यासः क्रियते। तत्र पर्वतो वह्निमान् इति केनचित् उपदेशः कृतः। पर्वतो वह्निमान् इति उपदेशः कृतः, तथा तत्र सम्प्रतिपत्तिः विश्वासो वा न जातः। तस्मै धूमवत्वात् इति हेतौ प्रयुज्यमाने धूमवत्वं च तत्र दृश्यते। तेन धूमे च वह्निव्याप्तिरपि तेन यदा बुध्यते अथवा तस्मै व्याप्तिः प्रतिपाद्यते, नूनं सः तृप्तो भवति। यः पर्वतो वह्निमान् इति उपदेशश्रवणमात्रेण न तृप्यति, तम् उपदेशं न अवगच्छति, तथापि व्याप्तिविशिष्टधूमवत्ताज्ञानेन, इयं खलु युक्तिः, तां युक्तिं श्रुत्वा पर्वतो वह्निमान् इमं विषयं सः अवगन्तुं प्रभवति। एवञ्च युक्तिश्रवणेन तत्र कश्चित् अतिशयः उपलब्धः। अत्र तु तथा कोऽपि अतिशयः नोपलब्धः। युक्तिश्रुता इदानीं कोऽपि अतिशयो नोपलब्धः इति विचारः। तत्र किं वक्तव्यम् इत्युक्ते, इदमेव वक्तव्यम्, एतावता अपि अस्माभिः भवदभिलषिता युक्तिः न उक्ता। युक्तिस्तु इतः परमेव वक्ष्यते। युक्तिस्तु इतः परमेव वक्ष्यते। युष्माभिः युक्तिः न श्रुता। अतएव पूर्वोक्तरीत्या श्रुतिवाक्यश्रवणापेक्षया कोऽपि अतिशयो नोपलब्धः इत्युक्ते तस्य कारणं तदेव, युक्तिः एतावता नोक्ता। किं तर्हि एतावत्पर्यन्तम् उक्तम् इति चेत्, मिथ्यात्वानुमानस्य प्रयोगः कथं भवेत्। मिथ्यात्वानुमानस्य प्रयोगः, प्रयोगो नाम परार्थानुमाने निर्देशः। परं प्रति निर्देष्टुं योग्यं स्वरूपं किं, तत्र पक्षस्य स्वरूपं किं भवेत्, साध्यस्य स्वरूपं किं भवितुमर्हति, हेतोः स्वरूपं किं भवितुमर्हति, तावदेव जातं। दृष्टान्तः कः
इत्येतत् प्रदर्शितम्। तत्र सम्भाविताः हेतुदोषाः के भवन्ति इति एतावता पूर्णं न आलोचितमस्ति। केचन हेतुदोषाः तत्र हेतोः निर्देशकाले हेतोः निर्देशसम्बन्धिनः केचन दोषाः। स्वरूपासिद्धिर्न भवेत्, हेतोः निर्देशकाले व्यभिचारो न भवेत्, स्वरूपासिद्धिर्न भवेत्। एवं सामान्यतः केचन पुरस्फूर्तिकाः दोषाः भवन्ति खलु। पुरस्फूर्तिकाः हेतुस्वरूपश्रवणमात्रेण केचन दोषाः अस्माकं प्रतीयन्ते। ते सन्ति न वा इति तु परीक्षा जाता। एवमेव साध्यस्वरूपनिर्देशकाले सिद्धसाधनं न भवेत्, अर्थान्तरं न भवेत्, तस्य साध्यस्य पक्षे समन्वयकाले मिथ्यात्वसिद्धिर्भवेत् इत्यादि सामान्यांशाः। साध्याप्रसिद्धिर्न भवेत्। एतत् सर्वं परीक्ष्य यदा निर्देष्टव्यं साध्यं तदा निर्देष्टुं योग्यं स्वरूपं किम् अस्ति, एवमेव पक्षः कः भवति इति उक्तम्। एतावत् मात्रमेव एतावता ग्रन्थेन, अद्वैतसिद्धिग्रन्थेन निरूपितमस्ति, न तु ततोप्यधिकम्। एवञ्च किं वदामः, लोकरीत्या उदाहरणं वक्तव्यं चेत् प्रयाणाय यानं सज्जीकृतं। किमस्ति? प्रयाणाय यानं सज्जीकृतं, तावदेव। इतः परं प्रयाणं कर्तव्यमस्ति। अनेन अस्य यानस्य चालनं कृत्वा अग्रे गन्तव्यमस्ति, तत्सर्वम् अवशिष्टं वर्तते। इयमेव रीतिः मिथ्यात्वनिश्चय विचारस्य। यतोहि मिथ्यात्वं जगन्मिथ्यात्वं एतावता अस्माभिः परोक्षतया ज्ञातम्, इतः परम् अपरोक्षतया ज्ञायते इति स्थितिर्नास्त्येव। ब्रह्मस्वरूपविषये एवं वर्तते। इदानीं श्रुतितात्पर्यविचारेण ब्रह्मस्वरूपम् इत्थं वर्तते, सत्यं ज्ञानम् अनन्तं ब्रह्म इत्येवं श्रुतिवाक्यात् ब्रह्मस्वरूपम् अवगतं, तत् परोक्षतया अवगतम्। इतः परम् अपरोक्षो ब्रह्मसाक्षात्कारः इति किञ्चित् सम्भाव्यते। श्रवणमनननिधिध्यासनाद्यनन्तरं तत्र श्रवणमननाभ्यां यावत् सिद्ध्यति तावत् सिद्ध्यत्येव पाण्डित्यं। श्रुतितात्पर्यम् इत्थं वर्तते इति निश्चेतुं शक्यं, नास्ति सन्देहः। अथापि तत्स्वरूपसाक्षात्कारः इति तु अवशिष्यते। अवगतिपर्यन्तं ज्ञानम् इत्युच्यते भाष्यकारैः। ननु ब्रह्मश्रुतं संसारो न निवृत्तः खलु इत्युक्ते सत्यं श्रुतं न अवगतम् इत्युच्यते समन्वयाधिकरणे। न अवगतम् इत्यस्य कोऽर्थः? साक्षात्कारो न जातः। एवञ्च सर्व संशयसमाप्तौ विपरीतवासना निवृत्तौ पश्चात् साक्षात्कारः इति संभाव्यते ब्रह्मविषये। परन्तु जगन्मिथ्यात्वविषये जगन्मिथ्यात्वसाक्षात्कारः इति किमपि नास्ति। जगन्मिथ्यात्वं न साक्षात् कर्तुं शक्यं। परोक्षज्ञानमेव जगन्मिथ्यात्वविषये संभाव्यते, न तु अपरोक्षजगन्मिथ्यात्वज्ञानम्। यद्यपि मिथ्यात्वं प्रत्यक्षीकर्तुं न शक्यते इति न, जगन्मिथ्यात्वं प्रत्यक्षीकर्तुं न शक्यते इति मया उक्तं। शुक्तौ प्रतीयमानस्य रूप्यस्य मिथ्यात्वं प्रत्यक्षेण ग्रहीतुं शक्यते। नात्र रजतमस्ति इति इदं प्रत्यक्षज्ञानम्। अनुपलब्धिप्रमाणेन जायमानं ज्ञानमपि प्रत्यक्षम् इति स्वीकृतम्। अभावज्ञानं खलु मिथ्यात्वज्ञानं। तर्हि अभावप्रमाणम्, अभावग्राहकं प्रमाणम् अनुपलब्धिप्रमाणम् इति स्थिते अनुपलब्धिप्रमाणेन जायमानज्ञानस्य अभाव ज्ञानं प्रत्यक्षज्ञानम् इति कर्तुं शक्यं। तस्मात् रूप्यादीनां मिथ्यात्वं प्रत्यक्षीकर्तुं शक्यं, परन्तु सकलजगन्मिथ्यात्वम् इत्येतत् न प्रत्यक्षीकर्तुं शक्यते।
तस्मात् मिथ्यात्वविषयकप्रत्यक्षज्ञानं पश्चात् भविष्यति, तदा एव मम सर्वसन्देहः अपनयो भविष्यति इति केनापि प्रत्याशा न कर्तव्या, तथा किमपि नास्ति। अनेन शास्त्रविचारेण जायमानो यो निश्चयः स एव मिथ्यात्वनिश्चयः। परन्तु सः अप्रामाण्यज्ञान अनास्कन्दितः अपेक्षते। विषयः यदा भवति तदा उपयोगो नास्ति। उत्पन्ने ज्ञाने प्रामाण्यसन्देहोऽपि न भवेत्। तथाविधः निश्चयः सम्पादनीयः अस्ति। एतदर्थम् अनुमानं प्रयुज्यते इत्युक्तम्। तत्र मया इदमपि उक्तम्, अनुमानं पूर्वपक्षिणां सकाशे कथं प्रयोक्तव्यम् इत्यत्र अनेके नियमाः वर्तन्ते। तान् नियमान् सर्वान् अनुसृत्य पक्षः, साध्यं, हेतुः, दृष्टान्तः, एतत् चतुष्टयं खलु अनुमानप्रयोगे मुख्यं भवति। एतत् चतुष्टयं कथं निर्देष्टव्यम् इत्येतावन्मात्रमेव इदानीं हेतुनिरूपणपर्यन्तेन अद्वैतसिद्धिग्रन्थेन निरूपितमस्ति। लोके युक्तिः युक्तिः इति शब्देन उच्यमानं तु वस्तुगत्या तर्कः। तर्क एव युक्तिशब्देन उच्यते। तर्को नाम कः? व्याप्यारोपेण व्यापकारोपस्तर्कः इत्युच्यते। तत्र अनुकूलतर्काः इति वर्तन्ते, प्रतिकूलतर्काः इति च वर्तन्ते। युक्तिस्तु अनुभवेन सन्निकृष्यते इति भगवत्पादैः उक्तं खलु। दृष्टसाम्येन च अदृष्टमर्थं प्रतिपादयन्ती युक्तिः अनुभवेन सन्निकृष्यते। कः अभिप्रायः इत्युक्ते, तर्काः यदा कर्तव्याः, तर्काः कियत्पर्यन्तं कर्तव्याः? स्वक्रिया व्याघातपर्यन्तं। स्वानुभवविरोधः स्यात्। यद्येवम् उच्येत तर्हि एवं स्यात्, तदप्यस्तु इत्युक्ते तदपि न वक्तुं शक्यते। एवं रीत्या उपरि तर्कान् आनीय अनुभवपर्यन्तं, यदा स्वानुभवविरोधपर्यन्तं यदा आपाद्यते, अस्तु स्वानुभवविरोधः इति केनापि प्रष्टुं न शक्यते। तर्कशङ्कावधिर्मतः इति उदयनाचार्यैः उक्तं। शङ्कायाः अवधिस्तर्कः। यावत्पर्यन्तं शङ्काः अनुवर्तन्ते तावत्पर्यन्तं तर्काः वक्तव्या एव। स्वसाध्यस्य पक्षे सिद्ध्यर्थम् अनुकूलास्तर्काः, विपक्षे वारकास्तर्काः, विपक्षबाधकास्तर्काः, प्रतिपक्षिणः अनुमानस्य विरोधिनस्तर्काः, एते सर्वे तर्काः वक्तव्याः। एते तर्काः यावत्पर्यन्तं नोच्यन्ते तावत्पर्यन्तं युक्तिः उक्ता इति न भवति। इयमेव युक्तिः। तर्कशब्देन शास्त्रे यदुच्यते सा एव युक्तिः इति अवगन्तव्यम्। पर्वतो वह्निमान् इत्यत्र उपदेशमात्रेण न ज्ञातं धूमवत्वादिति श्रवणकाले तु सर्वं ज्ञातम् इति उच्यते भवता। तत्र सर्वं ज्ञातम् इति कथं? तत्रापि सर्वं न ज्ञातं। तत्रापि तर्काः अपेक्ष्यन्ते एव। धूमः अस्तु वह्निर्मास्तु इति पृच्छन्तं प्रति यदि वह्निर्न स्यात् तर्हि धूमोऽपि न स्यात्। वह्निं विनापि धूमः अस्तु इति पृष्टे तथा न। यदि वह्निं विना धूमो भवेत् तर्हि धूमस्य वह्निजन्यत्वं न स्यात्। धूमस्य वह्निजन्यत्वं न स्यात्। धूमस्य वह्निजन्यत्वं मास्तु इति पृष्टे धूमार्थिनः तव वह्नौ प्रवृत्तिर्न स्यात्। धूमम् इच्छतः पुरुषस्य वह्नौ प्रवृत्तिः दृश्यते। वह्निनैव धूमः सिद्ध्यति इति कृत्वा खलु सा प्रवृत्तिः। सा च प्रवृत्तिः तवापि दृष्टा, तवापि अनुभवसिद्धा। तस्मात् तथा मम अनुभवो नास्ति इति त्वया यदि उच्यते तर्हि ततः परं सः वाद अनर्हः, निग्रहस्थानम् इति उच्यते। एवञ्च किं भवति? तर्कम् उक्त्वा उपरि तर्कम् उक्त्वा स्वानुभवविरोधपर्यन्तम् आनेतव्यम्। स्वानुभवविरोधपर्यन्तं यदा आनीयते तदानीं ततः परं तत् अवश्यं स्वीकर्तव्यं भविष्यति। तस्मात् सः स्वीकरिष्यति इति स्थितिः। अत एव उक्तं भाष्यकारैः युक्तिः अनुभवेन सन्निकृष्यते। अनुभवपर्यन्तम् आनीय स्वक्रियाविरोधपर्यन्तं,
स्वानुभवविरोधपर्यन्तम् आनीय तर्कः अस्मान् तत्र प्रमेयं प्रति नयति। अतः तर्काः अपेक्षन्ते, तत्रापि अपेक्षन्ते। परन्तु किं भवति, पर्वतो वह्निमान् धूमात् इत्यत्र यः वक्तव्यस्तर्कः सः स्वरससिद्धः लोके, सोऽपि तर्कः न विशिष्य केनापि उपदेष्टव्यः। स तु लोके स्वभावत एव कस्तर्कः वक्तव्यः इति तु सर्वैः स्वयमेव ऊहितुं शक्यते। तस्मात् तत्र हेतुश्रवणमात्रेण तर्काः अपि श्रोतॄणां बुद्धिम् आयान्ति इति कृत्वा तत्र युक्तिः अवगतैव, उपदेशं विनैव अवगता इति कृत्वा तत्र हेतुश्रवणमात्रेण कश्चित् अतिशयः अवगन्तुं शक्यते। अत्र किं भवति, मिथ्यात्वे साध्ये, मिथ्यात्वं यदा साध्यते तदा अनेके तर्काः इतः परं वक्तव्याः भवन्ति। ते च तर्काः स्वयमेव व्युत्पन्नेन अपि स्वयं ऊहितुम् अशक्याः भवन्ति, आचार्येणैव उपदेष्टव्याः भवन्ति, स्वयं न स्फुरन्ति इति कृत्वा तत्र हेतुश्रवणमात्रेण अस्माकं किमपि श्रुतम् इति प्रतीतिर्न भवति। मिथ्यात्वसिद्ध्यनुकूलं किमपि मया प्राप्तम् इति अस्माकम् अनुभवो न भवति। तस्य कारणम् इदमेव। अतः अनेकानि प्रकरणानि इतः परं तर्कनिरूपणाय प्रवृत्तानि वर्तन्ते। पश्यन्तु, जल्पकथायां वादकथायामपि तथैव। का रीतिः, कस्मिंश्चित् प्रयोगे प्रदर्शिते पूर्वपक्षिणा अथवा प्रतिपक्षिणा तत्र हेत्वाभासाः वक्तव्याः। मया नाङ्गीक्रियते इति कथनेन न प्रयोजनमस्ति। प्रतिज्ञामात्रेण न अर्थः सिद्ध्यति। हेतुर्निरूपणीयः। हेतौ निरूपिते सति हेत्वाभासाः वक्तव्याः। प्रतिपक्षिणा तं जेतुं हेत्वाभासाः वक्तव्याः। हेत्वाभासेषु उच्यमानेषु प्रतिपक्षिणा सः परिहर्तव्यः। प्रतिपक्षिणा वा केनचित् यः जेतुमिच्छति तेन किं कर्तव्यं, परस्य हेतौ हेत्वाभासाः उद्भावनीयाः। परेण उद्भावितेषां हेत्वाभासानां परिहारो वक्तव्यः। एतत् सर्वम् अग्रे वक्तव्यम्। अनन्तरम् अनुकूलतर्काः निरूपणीयाः, प्रतिकूलतर्काश्च निरूपणीयाः। एतदनुसारेणैव अग्रे सिद्धिग्रन्थः प्रवर्तते। इतः परं बाधनिरूपणं, प्रत्यक्षबाधः, साक्षिबाधः, अनुमानबाधः, आगमबाधः इत्येवम् अनेके बाधाः चिन्त्यन्ते। तेषां सर्वेषां बाधानाम् उत्तरमुच्यते। एवञ्च प्रत्यक्षविरुद्धं किमपि साधयितुं वयं न प्रवृत्ताः। मिथ्यात्वसिद्धान्तः प्रत्यक्षविरुद्धोऽपि साधनीयः इति न वयं प्रवृत्ताः। तथा केनापि न शक्यते साधयितुं। किन्तु प्रत्यक्षविरोधो नास्ति अत्र इत्येव निरूपयिष्यामः। तत् कथं निरूपणीयम् इति तु अग्रे एव स्फुटं भविष्यति, न तु एतावत्पर्यन्तेन हेतुनिरूपणपर्यन्तेन ग्रन्थेन। तस्मात् इदम् अनुमानम् अनेकतर्क अवष्टब्धं सत् तिष्ठति। अनेकैस्तर्कैः उपबृंहितं सत् तिष्ठति। ते तर्काः यावत्पर्यन्तं न ज्ञायन्ते तावत्पर्यन्तम् अस्माभिः कापि युक्तिर्न ज्ञाता इत्येव भवति। तत्र न किमपि आश्चर्यम्। अतः मिथ्यात्वसाधकम् अनुमानं श्रुत्वापि, हेतुपर्यन्तं निरूपणं श्रुत्वापि किमपि श्रुतम् इति, नूतनतया श्रुतम् इति अस्माकम् अनुभवो नास्ति इत्यस्य कारणम् इदमेव इति मया उक्तम्। श्रुत्यर्थे विवदमानं प्रति हेतुः उच्यते इत्युक्तं खलु। तत्र इदं प्रष्टुं शक्यते, इतः परमपि यः श्रुत्यर्थे विवदते तस्य अनुमाने विवादो न भवति वा? अनुमानेपि सः विवदते एव। यः विपरीतनिश्चयवान् सः पक्षान्तरं स्वीकरोति इति लोके अत्यल्पे विषयेपि न दृश्यते। अत्यन्तं क्षुद्रे विषयेपि कश्चित् यदा विपरीते पक्षे स्थितः, स्थिर इव स्थितः, स तु परपक्षं न अङ्गीकरोति, तत्र विवादो न भवति इति नास्ति। तर्हि किं प्रयोजनम् इति चेत् तदेव उक्तं, युक्तिस्तु अनुभवेन सन्निकृष्यते इति। किं भवति,
युक्तिनिरूपणेन स्वानुभवपर्यन्तं यदा युक्तिः निरूपयितुं शक्यते स्वानुभवस्तु तेन अपलपितुं न शक्यते। स्वानुभवस्य अपलापो न कर्तुं शक्यते इति स्थितेपि यः विपरीतपक्षे स्थितः स तु हृदयेन पक्षान्तरम् अङ्गीकरोति इति नास्ति, परन्तु किं भवति, तदीयः यः विपरीतपक्षे यः निर्णयः सः शिथिलीभवति। सत्यत्वनिर्णयः यः अस्ति लोके, प्रपञ्चस्य सत्यत्वनिर्णयः केनचित् प्रमाणेन सम्पादितः यः सत्यत्वनिर्णयः सः प्रथमतः शिथिलीकर्तव्यः। निश्चयः खलु प्रतिबन्धकः, सत्य एव अयं प्रपञ्चः इति निश्चय एव प्रतिबन्धकः। तादृशनिश्चयजन्यवासनैव विपरीतवासना इत्युच्यते। इयं विपरीतवासना प्रथमतः शिथिलीकर्तव्या, अन्यथा श्रुत्यर्थो ग्राहयितुं न शक्यते। अत एव मया आरम्भे उक्तं श्रुतिः मिथ्यात्वं न प्रतिपादयति इति न, प्रतिपादयत्येव खलु। किमर्थं तर्हि नाङ्गीकरोषि इति पृष्टे विपरीतवासनैव हेतुः कारणं। तस्मात् विपरीतवासना इयं कथम् उत्पन्ना इति विपरीतवासनायाः हेतुश्चिन्तनीयः। कः तत्र हेतुः? विपरीतप्रमाणानि सत्यत्वग्राहकाणि प्रमाणानि बहूनि अस्माकम् उपलब्धानि वर्तन्ते। तानि प्रमाणानि तथा किं त्यक्त्वा तैः प्रमाणैः प्राप्तम् अनुभवम् अपरीक्ष्य अस्माभिः यत्किमपि स्वीकर्तुं न शक्यते इति कृत्वा तत्र सत्यत्वनिश्चये किमपि दार्ढ्यम् आगतम्। अत एव मिथ्यात्वनिश्चयः श्रुत्या उच्यमानोऽपि श्रोतुं हृदयं न प्रविशति इति स्थितिरागता। एतदर्थं किं कर्तव्यं? प्रथमतः अनुमानेन साक्षात् मिथ्यात्वनिश्चयो भवति इति नास्ति, अथापि अनुमानप्रयोगः प्रदर्श्यते। तत्र अनेके तर्काः श्राव्यन्ते। एवञ्च एतेषु सर्वेषु तर्केषु अनुसन्धीयमानेषु सत्सु सत्यत्वनिर्णयः प्रथमतः शिथिलीभवति। जगत् सत्यत्वनिर्णये तथा विश्वासो न कर्तव्यः इति प्रथमतः कश्चन अभिप्रायविशेषः आयाति। एवं ये अनुसन्धानं कुर्वन्ति, इदं यदा आयातं तदा इदानीं श्रुत्या शाब्दबोधं प्राप्तुं प्रतिबन्धः अपगतः। प्रतिबन्धकः आसीत् विपरीतनिश्चयः। मानान्तरे रणसत्यत्वं गृहीतम् इति निश्चये एव प्रतिबन्धकः आसीत्। तादृशप्रतिबन्धकम् इदानीम् अपनीय सन्देहग्रस्तः कृतः सः, सोऽपि अलम्। यतः सत्यत्वे सन्देहो जातः। सन्देहो जातश्चेत् श्रुत्यर्थग्रहणे किं तव बाधकमस्ति? अत एव पश्यन्तु, श्रुत्या अर्थे उच्यमानेपि किमर्थं न स्वीकरोषि? इदानीं तर्कैः सत्यत्वनिर्णये शिथिलीकृते श्रुत्यर्थो न स्वीकर्तव्यः इत्यत्र किञ्चित् बीजं नास्ति। यतः श्रुत्यर्थं स्वीकर्तुमेव सर्वेपि आस्तिकाः प्रवृत्ताः उत्सर्गतः। स्वर्गकामो यजेत इत्यत्रापि इयमेव स्थितिः। स्वर्गः यागस्वर्गस्य कारणम् इत्युच्यमाने वर्तते विरोधः। यागः कृतः स्वर्गो नोपलभ्यते, अयमपि विरोध एव। अस्य विरोधस्य परिहारः कः वक्तव्यः? स्वर्गो नोपलभ्यते इत्येतावता श्रुतेः आशयः अन्यः इति न। स्वर्गकामो यजेत इति वाक्यं श्रुत्वा यः अर्थः प्रतीयते, कः अर्थः प्रतीयते? स्वर्गकामस्य यागस्साधनम् इत्यर्थः प्रतीयते एव, न प्रतीयते इति न। अर्थस्तु प्रतीयते, शाब्दबोधो लब्धः, परन्तु कथम् अयं शाब्दबोधः प्रामाणिको भवति? यागः कृतः, स्वर्गो नोपलब्धः, कथम् अयं वाक्यार्थः प्रामाणिको भवति? तस्माद् अयं वाक्यार्थस्त्यक्तव्यः इति कश्चित् मन्येत। तं प्रति किं वक्तव्यं? तथा न, स्वर्गः इति अयं पदार्थः आमुष्मिको वर्तते, तस्माद् इदानीं नोपलभ्यते। तदुपरि सः पृच्छति, आमुष्मिकस्य कस्यचित् फलस्य इदानीन्तन अनुष्ठीयमानं कर्म कथं कारणं भवति इति। तदा मध्ये कश्चित् व्यापारः कल्पयितुं शक्यते। एतत् सर्वं यदा उच्यते तदा किं भवति? अयं वाक्यार्थः न त्यक्तव्यः, केनचित् रूपेण सः समर्थयितुं शक्यते। तर्हि श्रुत्या प्रतीयमानः, तात्पर्येण प्रतीयमानः अर्थः न त्यक्तव्यः इति तु सर्वेषाम् आस्तिकानां
सम्प्रदाये निश्चितमेव अस्ति। एवञ्च श्रुत्या प्रतीयमानस्य अर्थस्य त्यागः यदि कर्तव्यः, कदा कर्तव्यः? कथमपि सः अर्थः समर्थयितुं न शक्यते चेत् इति स्थितिः सर्वत्र वर्तते। यद्येवं न तर्हि स्वर्गकामो यजेत तत्रापि वाक्यार्थस्त्यक्तव्य एव प्रत्यक्षबाधेन। कुतो न त्यज्यते? तत्रापि त्यज्यताम्। हाँ, तथा न, तत्र किञ्चित् प्रकल्प्यते, किञ्चित् मध्ये प्रकल्प्यते चेत् अयं श्रुत्या उक्तः कार्यकारणभावः अस्माभिः समर्थयितुं शक्यते। तस्मात् सः वाक्यार्थः न उपेक्षणीयः इति किल आस्तिकानां निर्णयः। तथा सति तुल्यम् अत्रापि मिथ्यात्वम् उपदिश्यते, सत्यत्वम् उपदिश्यते ब्रह्मणः। एवं स्थिते अयं वाक्यार्थः किमर्थं त्यज्यते? जीवब्रह्म ऐक्यम् उपदिश्यते, इदं प्रत्यक्षविरुद्धम् इति भवता त्यज्यते। कुतः प्रत्यक्षविरुद्धं? प्रत्यक्षविरोधः परिहर्तुं शक्यते वा इति यत्नः न कर्तव्यो वा? अवश्यं कर्तव्य एव। यदि क्रियते तर्हि सः सफलो न भवति वा? भवत्येव। तर्हि यया कयाचित् युक्त्या तात्पर्येण प्रतीयमानः श्रुत्यर्थः यदि समर्थयितुं शक्यते तर्हि सः समर्थनीय एव इति तु अस्मिन् निर्णये खलु वयं सर्वे स्थिताः। तं निर्णयम् आलोच्यैव वयमपि मिथ्यात्वानुमाने प्रवर्तामहे। अत्र अनेकाः युक्तयः उच्यन्ते। आसु युक्तिषु अनुसन्धीयमानासु तव मिथ्यात्वनिश्चयो भवति न वा इत्यन्यते। तत् सत्यत्वनिश्चयस्तु शिथिलीभवति नूनम्, अवश्यं शिथिलीभवति। तस्मात् सत्यत्वनिश्चये शिथिलीकृते इतः परम् अनुमानस्य कार्यमेव नास्ति इति वदामि। श्रुतिरेव मिथ्यात्वं ग्राहयिष्यति इति वक्तव्यमस्ति। अनुमानं च अनुमितिं च जनयिष्यति। यतः सन्देहो न प्रतिबन्धकः। तर्के सति सन्देहो न प्रतिबन्धकः। यत्र तर्को नास्ति तत्रैव प्रतिबन्धकः। साध्यसन्देहोऽपि पक्षेऽपि साध्यसन्देहः व्यभिचारसन्देहजननद्वारा प्रतिबन्धकः इत्युक्तम्। परन्तु यत्र तर्को वर्तते, तर्कैः उपष्टब्धं यद् अनुमानं, तत्र सन्देहः अकिञ्चित्करः। तस्मात् तर्काश्च वक्तव्याः, वक्ष्यन्ते च तर्काः। तैस्तर्कैः उपबृंहितम् इदम् अनुमानं मिथ्यात्वं साधयिष्यत्येव इति सिद्धिकाराणाम् आशयः। सिद्धिकाराणाम् इति न, सर्वेषां विचारकाणां शास्त्रकाराणां स एव आशयः। ये केचन यत्किञ्चित् अनुमानेन साधयन्ति तेषां सर्वेषामपि अयमेव आशयः। ईश्वरानुमानेपि क्षित्यङ्कुरादिकं कर्तृजन्यं कार्यत्वात् इति कथनमात्रेण किमपि नायाति। तत्र तर्काः वक्तव्याः, वक्ष्यन्ते च तर्काः। अत्र इदमपि विचारणीयं। भाष्यकारास्तु तर्केण किमपि साधयितुं न शक्यते इति वदति। भाष्यकाराः इति न, सूत्रकाराः वदति। तर्काप्रतिष्ठानाद् अन्यथानुमेयमिति चेत् एवमपि अविमोक्षप्रसङ्गः इति तत्रैव सूत्रम्। कः अर्थः? तर्कास्तु अप्रतिष्ठिताः भवन्ति। तर्कस्य काष्ठा एव नास्ति इत्युक्ते उपर्युपरि अन्यः तार्किकः अन्यं तर्कं श्रावयिष्यति। एकस्तर्कः अन्येन तर्केण पराहतः भवति। एवं स्थिते तर्कः किं साधयिष्यति इति शङ्का स्यात्। अस्याः शङ्कायाः समाधानं तत्रैव उक्तं। तस्मिन्नेव सूत्रे मध्यभागः अस्ति। तर्काप्रतिष्ठानादिति चेत् एवमपि इत्युक्ते किं? न हि सर्वोऽपि तर्कः अप्रतिष्ठितः इति वक्तुं शक्यं। मध्ये कोटिः उक्ता भाष्यकारैरेव। प्रथमतः तर्काः अप्रतिष्ठिताः, अप्रतिष्ठितत्वं तर्काणां भूषणमेव इत्यादिकम् उक्तं। परन्तु तदुपरि शङ्का जाता, किं सर्वेपि तर्काः अप्रतिष्ठिताः इति वक्तुं शक्यं वा? यतोहि तर्काणाम् अप्रतिष्ठितत्वमपि त्वया तर्केणैव निरूप्यते। अयमपि तर्कः अप्रतिष्ठितो वा? तर्हि तर्कस्य अप्रतिष्ठितत्वसाधकस्तर्कः अप्रतिष्ठितश्चेत् तर्कः प्रतिष्ठितः इति आयाति। तस्मात् न हि सर्वे तर्काः अप्रतिष्ठिताः भवन्ति, केचित् तर्काः तु प्रतिष्ठिताः अपि भवन्ति किल इत्युक्ते सत्यम् इति अङ्गीकृतं भाष्यकारैः। अङ्गीकृतं। सर्वोऽपि तर्कः अप्रतिष्ठितः, तर्को न कर्तव्यः इति न भाष्यकाराणाम् आशयः। तैरपि अन्यत्र स्तोत्रे श्रुतिमतस्तर्कोऽनुसन्धीयताम् इत्युक्तम्। श्रुतिमतस्तर्कः
श्रुतिमान् तर्कः इत्युक्ते श्रुत्युक्तस्य अर्थस्य साधकस्तर्कः अथवा तर्केण अनुगृहीता श्रुतिः परस्पर अनुग्राह्यानुग्राहकभावः तर्कश्रुत्योः केवलं श्रुतेः इति न सर्वस्यापि प्रमाणस्य तर्कः अनुग्राहकः अपेक्षते एव इति वक्तव्यम्। यतोहि पश्यन्तु लोकेपि कश्चित् पदार्थः दृश्यते अवयवैः आरब्धः कश्चन अवयवी दृश्यते इति मया उच्यते। दृश्यते खलु चक्षुषा दृश्यते तन्तुभिरारब्धः पटो दृश्यते। अत्र किञ्चित् तर्कस्य अपेक्षा अस्ति वा नास्ति इति चिन्त्यते। परन्तु तथा न कश्चित् बौद्धः आगत्य वदेत् अयं दृश्यमानस्त्वया दृश्यमानः पदार्थः किञ्चित् पदार्थान्तरमेव न परमाणुपुञ्जः सः। दृश्यमानः पटो वा घटो वा परमाणूनां पुञ्जः इति वदन्तं प्रति इदानीं प्रत्यक्षं नोपयुज्यते। भो मया प्रत्यक्षेण दृश्यते किं त्वया दृश्यते मयापि दृश्यते किं तत् अतिरिक्तपदार्थो न इति विरूमः खलु परमाणूनां पुञ्ज एव इति। इदानीं प्रत्यक्षं तत्र गतं प्रत्यक्षस्य स्थानं गतं तर्को वक्तव्यः। यद्ययं परमाणुपुञ्जः स्यात् तर्हि अप्रत्यक्षः स्यात् किमपि तर्को वक्तव्यः। तर्कान् उक्त्वा सः प्रतितर्कं वदिष्यति तदुपरि तर्कः वक्तव्यः। एवञ्च तर्कैरेव सर्वं प्रतिष्ठाप्यते इत्येव स्थितिः। परन्तु अप्रतिष्ठितस्तर्कः कः प्रतिष्ठितस्तर्कः कः इत्यत्र विवेकः आवश्यकः इति भाष्यकारैरुक्तं। तत्र केचन विषयाः तर्कस्य गोचराः एव न भवन्ति। तत्र केवलस्तर्को न वक्तव्यः। तर्कस्य सर्वत्र उपयोगो वर्तते। इदानीं स्वर्गकामो यजेत इत्यत्रापि तर्कस्य उपयोगः वर्तते। स्वर्गकामो यजेत इति श्रुत्यर्थनिर्णयायापि तर्कस्य उपयोगः इदानीमेव कृतः। मध्ये व्यापारकल्पनादिकं तर्कस्यैव स्थानं विषयः तर्केणैव सः कल्प्यते। श्रुत्यर्थतात्पर्यनिर्णयाय तर्काः एव क्रियन्ते अस्माभिः। यद्यत्र यदि इदं वाक्यं ब्रह्मपरं न स्यात् तर्हि ब्रह्मपर उपक्रम उपसंहारौ न स्याताम् तर्क एव अयम्। तस्मादिदं वाक्यं ब्रह्मपरमेव। एवञ्च वाक्यार्थनिर्णयोऽपि तर्केणैव क्रियते। अत एव तर्कः द्विविधः। केचन मीमांसातर्काः मीमांसान्यायाः इत्युच्यन्ते। इमे वाक्यतात्पर्यनिर्णायकाः न्यायाः तर्काः। श्रवणमपि तर्क एव मननमपि तर्क एव। श्रवणात्मकतर्कस्य को विशेषः इत्युक्ते वाक्यार्थतात्पर्यनिर्णायकास्तर्काः ते। मननं नाम वाक्यार्थनिर्णायकतर्को न किन्तु स्वतन्त्रा उपपत्तिः अनुमानस्य अनुग्राहकास्तर्काः मननशब्देन उच्यन्ते। श्रवणशब्देनापि तर्क एव उच्यते मननशब्देनापि। अनुमानस्य अनुग्राहकास्तर्काः मननकाले व्याप्रियन्ते। निदिध्यासनकाले तर्काणां स्थानं नास्ति। श्रवणमननयोः तर्कप्रयोगे एव विशिष्यते। परन्तु केचन विषयाः जगत्कारणं किं ब्रह्मस्वरूपं किम् इत्यादि विषये केवलस्तर्को न प्रवर्तते। तत्रापि तर्काः प्रवर्तन्ते। श्रुतितात्पर्य अनुसन्धानानन्तरं तदनुकूल्येन प्रवर्तनीयाः तर्काः। श्रुत्या एव तर्काः केचन प्रदर्श्यन्ते। ते तर्काः तत्र उपयुज्यन्ते। अनुसारिणः अन्ये तर्काः उपयुज्यन्ते। एवञ्च स्वतन्त्रतर्कस्य तत्र स्थानं नास्ति। यतः श्रुत्यैकनिर्णयः कश्चन अंशः तत्र अस्ति। जगन्मिथ्यात्वविषयेपि तदस्ति एव। पश्यन्तु यदि जगन्मिथ्यात्वग्राहकं किमपि श्रुतिवाक्यं न स्यात् तर्हि अत्र स्वतन्त्रतर्केण किमपि कर्तुं न शक्यते। परन्तु स्थिते वाक्ये तम् अर्थं दृढयितुं श्रुत्यर्थग्रहणदार्ढ्याय अनुमानमपि प्रमाणं भवद् अस्माभिर्न निवार्यते इत्युक्तं जन्माद्यधिकरणे। तस्मात् श्रुत्यर्थग्रहणदार्ढ्याय उपपत्तिसहिता श्रुतिः खलु प्रमाणं। यदि अत्र कापि उपपत्तिर्नास्ति तर्हि अर्थवादः स्यात्। वाक्येन उच्यते सत्यं, परन्तु वाक्यं किम् अर्थवादो न वा इति निश्चेतव्यम्। अर्थवादो न इति कथं निश्चीयते इत्युक्ते उपपत्तिसहितं चेत् अर्थवादो न। उपपत्तिः यदा परीक्ष्यते तदा विपरीतापि उपपत्तिर्लभ्यते अनुकूलापि उपपत्तिर्लभ्यते। तत्र विपरीताः काः उपपत्तयः अनुकूलाः उपपत्तयः काः इत्येतत् परीक्ष्य का उपपत्तिः अत्र प्रबला भवति तदनुसारेण श्रुत्यर्थः निर्णीतो भविष्यति। यदि कापि उपपत्तिर्न लभ्यते तर्हि अर्थवाद इति वक्तव्यम्।
स्वर्गकामो यजेत इति वाक्यम् अर्थवादो न इति कथम् उक्तं? तत्र समीचीना उपपत्तिर्लब्धा, तस्माद् अर्थवादो न। अपि च अर्थवादत्वे निर्णेतव्ये तत्र अनेके नियमाः सन्ति, तत्सर्वम् अनुसन्धाय एव अर्थवादः इति वक्तव्यं। झटिति अर्थवादः इति वक्तुं न शक्यते। तस्मात् एवं रूपेण विचार्यमाणे उपपत्तिः सर्वत्र अपेक्ष्यते, परन्तु कुत्रचित् श्रुत्यैकनिर्णयः अंशः भवति, तत्र तदानुकूल्येन उपपत्तयश्चिन्तनीयाः आस्तिकैः। आनुकूल्येन उपपत्तयश्चिन्तनीयाः। ताः उपपत्तयः यदा प्रबलाः भवन्ति तदा श्रुतितात्पर्यं तथैव निश्चितं भविष्यति इति तात्पर्यम्। तादृशास्तर्काः प्रतिष्ठिताः एव भवन्ति, न तु अप्रतिष्ठिताः। प्रबलप्रमाणेन अनुगृहीताः अथवा प्रबलस्य प्रमाणस्य अनुग्राहकाः। प्रबलप्रमाणेन अनुगृहीताः अथवा प्रबलप्रमाणस्य अनुग्राहकाः श्च ये तर्काः ते तत्र स्थिराः भवन्त्येव। तस्मात् सर्वोऽपि तर्कः अप्रतिष्ठितः इति न वक्तव्यम् इत्येव भाष्यकारैः उक्तम्। अत्र च एतादृशे विषये तर्कस्य अपेक्षा वर्तते। एकमेव अद्वितीयम् इति यदा श्रुत्या उच्यते, श्रुत्यैकगम्यं खलु इदम्, अत्र तर्कस्य प्रसरेव नास्ति इत्युक्ते तथा न। अद्वितीयम् इति खलु श्रुत्या उच्यते। तत्र द्वितीयम् इति शब्देन उपस्थाप्यमानं यत् दृश्यं जगत् तत् प्रत्यक्षस्य विषयः मानान्तरस्यापि विषयो वर्तते। तस्य का गतिः इति अनालोच्य श्रुत्यर्थो न केनापि ग्रहीतुं शक्यते। तस्मात् द्वितीयत्वेन दृश्यमानस्य पदार्थान्तरस्य का गतिः तत्र इति अनुक्त्वा अनुपन्यस्य श्रुत्यर्थो न निर्धारयितुं शक्यते इति कृत्वा तदर्थं तर्काः अनुसन्धेयाः। तादृशतर्कैः उपबृंहितम् इदम् अनुमानं साध्यसाधकं भवति इत्यभिप्रायेण सिद्धिकारैः विमतं मिथ्या दृश्यत्वादित्यत्र विमतम् इत्यस्य कोऽर्थः, मिथ्या इत्यस्य कोऽर्थः, दृश्यत्वादित्यस्य कोऽर्थः तावन्मात्रम् उक्तम् इति ज्ञातव्यम्। एतावता हेतुनिरूपणपर्यन्तेन ग्रन्थेन तर्कास्तु वक्ष्यन्ते। अत्र साध्यं यदा निर्देष्टव्यं, सिद्धसाधनादिकं यथा न स्यात् तथा निर्देष्टव्यम् इत्येव। इदं साध्यं निर्देष्टुं हेतुं निर्देष्टुं च वस्तुगत्या महत् अद्वैतशास्त्रपाण्डित्यं नापेक्ष्यते। तर्कशास्त्रपाण्डित्यम् अस्ति चेदपि पर्याप्तं। तत्र तर्कशास्त्रपाण्डित्यं यस्य अस्ति तस्य सकाशे गत्वा मया मिथ्यात्वसाधनाय एकः प्रयोगः वक्तव्यः, किञ्चित् उपदिश्यताम् इत्युक्ते तार्किकः पृच्छति, कुत्र कुत्र त्वया मिथ्यात्वं साधनीयम्? अत्र अत्र साधनीयं। किं मिथ्या न इति त्वया निश्चितमस्ति? इदं ब्रह्म मिथ्या न, असत् मिथ्या न। समीचीनम्। अस्तु, मिथ्यात्वं नाम आशयः कः तस्य? तत् मिथ्यात्वं नाम प्रतीयमानस्य पदार्थस्य प्रतीतिकालेपि अविद्यमानत्वम् इति आशयः। ओ समीचीनं। तत्र तर्हि लोके इदं कुत्र दृश्यते? प्रतीयमानस्य पदार्थस्य प्रतीतिकालेपि असत्वम् इति शास्त्रभाषया कथं वक्तव्यं? ब्रह्म तुच्छञ्च विहाय पक्षस्य निर्देशः कथं कर्तव्यः? एतत् सर्वं तर्कशास्त्रं यः जानाति सः वक्तुं प्रभवति। ज्ञायते खलु? प्रतीयमानस्य पदार्थस्य प्रतीतिकालेपि असत्वम् इत्ययम् आशयः कथं तर्कशास्त्रभाषया वक्तव्यः सः वक्ष्यति। तदेव मिथ्यात्वस्य स्वरूपम् आगतं। साध्यं निर्दिश्यताम्। हेतुः कथं वक्तव्यः? हेतुः इत्युक्ते पक्षे भवेत्, दृष्टान्ते भवेत्, अन्यत्र न भवेत्, तावदेव चिन्तनीयमस्ति। तथा निर्दिश्यमानः यः कोऽपि धर्मः हेतुर्भवति। एवञ्च प्रतिपक्षिणां सकाशे प्रदर्शयितुं योग्यम् एकं प्रयोगं किमुच्यते? तस्य स्ट्रक्चर् इति उच्यते खलु। तस्य स्वरूपं निर्धार्य दातुं न्यायशास्त्रं यः पठितवान् तस्य सकाशे भवता कन्सल्ट् कृत्वा सः उपस्थापयितुं शक्यते, तावदेव। अद्वैतशास्त्रस्य आकरपरिचयः एतत् सर्वं नापेक्षते। तत्सर्वं कुत्र अपेक्षते इत्युक्ते तर्कान् प्रयोक्तुम् अपेक्षते। इतः परं हेत्वाभासेषु उद्भाव्यमानेषु तत् परिहर्तुं, तत्र उपरि तर्कान् वक्तुं
तत्रैव अद्वैत शास्त्र पाण्डित्यम् अपेक्षते। तत्तु केवलेन तर्कशास्त्रेण न सिद्ध्यति, किन्तु श्रुतीनां तात्पर्यं किं, श्रुतिसन्दर्भाः के भवन्ति, प्रक्रियाः का भवन्ति, सर्वमेतत् ज्ञात्वा एव तर्काः वक्तव्याः, अन्यथा मध्ये पतिष्यति। तत्रैव पाण्डित्यम् अपेक्षते। मया बहुवारम् इदम् उच्यते, अनुमानं कर्तुं शास्त्रमेव न पठनीयम्, अनुमातुं किञ्चित् अनुमातुं शास्त्रं पठनीयं वा? लोके सर्वेपि अनुमानं कृत्वैव लोकव्यवहारं कुर्वन्ति। तर्हि तर्कशास्त्रमपि किमर्थं ज्ञातव्यम्? अनुमानं कर्तुं न, अनुमानं वक्तुं, परं प्रति परार्थानुमानं प्रयोक्तुं पक्षः कथं निर्देष्टव्यः, साध्यं कथं निर्देष्टव्यं, तर्काः के वक्तव्याः, कथं वक्तव्याः इत्यस्मिन् विषये शिक्षणं प्राप्तुमेव न्यायशास्त्रमर्यादाः ज्ञातव्याः। तां मर्यादाम् अज्ञात्वा सभायां भाषितुं न शक्यते। अनुमानं स्वयं कर्तुं शक्यते, परस्य कृते परार्थानुमानं प्रयोक्तुं न शक्यते इति एतदर्थमेव तर्कशास्त्रज्ञानम् अपेक्षते, न तु अनुमातुं, स्वयम् अनुमातुं। तत्र क्लेशो नास्ति। पक्षसाध्यादीनां निर्देशाय शास्त्रपाण्डित्यम् अपेक्षते, अनुमानपाण्डित्यम् अपेक्षते। तत्रापि मिथ्यात्वानुमानस्वरूपं प्रकटयितुं वेदान्तशास्त्रज्ञानं महत् नापेक्षते। सामान्यशास्त्रपरिचयः, मिथ्यात्वं कुत्र सिषाधैषितमिति ज्ञातव्यं, मिथ्यात्वस्वरूपं ज्ञातव्यं, तावदेव। तद् झटिति वक्तुं शक्यते अस्माभिः। तर्कास्तु पाण्डित्यं विना वक्तुं न शक्यन्ते। अतः तदर्थमेव महान् यत्नः कर्तव्यः इति तात्पर्यम्। अत एव श्रुत्यर्थे विवदमानं प्रति हेत्वन्तरमाः इत्युक्त्वा दृश्यत्वादिहेतवः व्याख्याकारैः अवतार्यन्ते। तत्र अन्यदपि एकं स्वारस्यं वदामि, तदुक्त्वा इदं भाषणम् उपसंहरामि। वस्तुगत्या पश्यन्तु, साध्यं प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वम् इति साध्यं निर्दिश्य कश्चित् हेतुः अपेक्षते। ज्ञाननिवर्त्यत्वात् इति हेतुः कर्तुं शक्यते खलु। यत्र यत्र ज्ञाननिवर्त्यत्वं तत्र तत्र मिथ्यात्वम् इति व्याप्तिरस्ति, अस्ति न वा? ज्ञाननिवर्त्यत्वात् इति हेतुः कर्तुं शक्यते। अथवा विमतं ज्ञाननिवर्त्यं प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वात् हेतुः कर्तुं शक्यते। अथवा विमतं ज्ञाननिवर्त्यं सदसद्विलक्षणत्वात् इति हेतुः कर्तुं शक्यते। अथवा विमतं सदसद्विलक्षणं ज्ञाननिवर्त्यत्वात् इति कर्तुं शक्यते। एवञ्च एतेषामेव परस्परं हेतुसाध्यभावः सङ्गच्छते न वा? इत्युक्ते सङ्गच्छते, परन्तु किं भवति, अयं हेतुः श्रवणमात्रेण पूर्वपक्षी नाङ्गीकरोति, स्वरूपासिद्धिं वदिष्यति। एकम् उदाहरणं, विमतं प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगी ज्ञाननिवर्त्यत्वात् इत्युक्तम् इति मन्यताम्। ज्ञाननिवर्त्यत्वं नाम किम्? अधिष्ठानसाक्षात्कारप्रयुक्त अवस्थितिसामान्यविरहप्रतियोगित्वम्, इदं खलु ज्ञाननिवर्त्यत्वम्। एतादृशं ज्ञाननिवर्त्यत्वं पक्षे नास्ति इति प्रतिपक्षी वदेत्। यतोहि हेतोः स्वरूपं पूर्वपक्षिणः सिद्धान्तिनश्च अनुमतं भवेत्। साध्यस्य स्वरूपं पूर्वपक्षिणः सिद्धान्तिनश्च अनुमतं न भवेत्। इत्युक्ते साध्यम् अन्यत्र सिद्धं भवेत्, पक्षे न सिद्धं भवेत्। हेतुः अन्यत्र पक्षे च सिद्धः भवेत्, अन्यत्र वा पक्षे अवश्यं, पक्षे दृष्टान्ते च सिद्धो भवेत्। एवं खलु, पक्षे दृष्टान्ते च सिद्धः खलु धर्मः हेतुर्भवति। पूर्वपक्षिणां रीत्या सिद्धान्तिनां रीत्या च सः सिद्धो भवेत्। एवं स्थिते ज्ञाननिवर्त्यत्वात् इति हेतुः यदा निर्दिश्यते, ज्ञाननिवर्त्यत्वं पक्षे नास्ति इति सः वदिष्यति। तदा अस्माभिः एतावता त्यक्तव्यमिति नास्ति, ज्ञाननिवर्त्यत्वं श्रुत्या सिद्धम् इति वक्तव्यं। का श्रुतिः? विद्वान् नामरूपाद् विमुक्तः इति। तर्हि तस्याः श्रुतेः अपि तात्पर्ये तस्य विवादः अस्ति एव। तस्याः श्रुतेः अस्मिन् अर्थे तात्पर्यमिति कथं निश्चितम् इति सः प्रक्ष्यति। तदा तत्रत्य तात्पर्यलिङ्गानि उक्त्वा विद्वान् नामरूपाद् विमुक्तः इत्यत्र ज्ञानेन निवर्त्यत्वम् उक्तं, ज्ञानेन निवर्त्यत्वं च सत्यत्वे अनुपपन्नम् इति तत्रैव तर्कान् उक्त्वा विद्वान् नामरूपाद् विमुक्त इत्यस्माद् वाक्यादेव
ज्ञाननिवर्त्यत्वम् इत्ययं धर्मः प्रपञ्चे विद्यते इति पूर्वपक्षिणां सकाशे त्वया यदि समर्थयितुं शक्यते तर्हि निर्दिश्यतां ज्ञाननिवर्त्यत्वं हेतुत्वेन कोऽपि क्लेशो नास्ति। परन्तु किं जातं हेतुस्वरूपसिद्ध्यर्थं पुनः श्रुत्यर्थ एव आश्रयणीयः। अवगतं वा? अयं हेतुर्न भवति इति न, परन्तु हेतुस्वरूपसिद्ध्यर्थं पुनः श्रुत्यर्थ एव आश्रयणीयः इत्यापतितम्। एवञ्च श्रुत्यर्थे विवदमानं प्रति इत्युक्ते कोऽर्थः? सर्वश्रुत्यर्थे विवदमानं प्रति इति। मिथ्यात्वसम्बन्धिन्यः याः श्रुतयः भवता उपन्यस्यन्ते, सर्वश्रुतिर्नाम सर्वश्रुतिः इति न, मिथ्यात्ववादिनां गोष्ठ्यां याः श्रुतयः प्रमाणत्वेन अभिमताः तासु सर्वासु श्रुतिषु तस्य विवादो वर्तते। नेह नानास्ति किञ्चन इत्यत्र कोऽपि विवादो नास्ति, विद्वान् नामरूपाद् विमुक्तः इत्यत्र विवादो वर्तते, एवं न, तत्राप्यस्ति विवादः, अत्राप्यस्ति। एवञ्च मिथ्यात्वग्राहिकाः याः श्रुतयः भवदभिमताः सर्वत्र विवदमानः सः अस्ति, तं प्रति तदन्तर्गतं किञ्चित् श्रुतिवाक्यम् आदाय ग्राह्यं यत् मिथ्यात्वं तत् हेतुत्वेन न समर्थनीयम् इति। इत्युक्ते तत् स्वरूपं हेतुत्वेन न वक्तव्यम्। एवमेव प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वम् इत्ययं धर्मः कस्मात् लब्धः? प्रपञ्चः प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगी इत्ययम् अंशः भवता कस्मात् लब्धः? नेह नास्ति किञ्चन इति वाक्यादिति वक्तव्यं। तस्यापि वाक्यस्य मम तात्पर्यसन्देहो वर्तते इति खलु प्रतिपक्षी वदेत्, अवश्यं तथैव वदेत्। अतः मया किमुच्यमानमस्ति, एते सर्वेपि धर्माः हेतुत्वेन निर्देष्टुं शक्याः एव, परन्तु कदा? तस्य श्रुतिवाक्यस्य तात्पर्ये यस्य विवादो नास्ति तं प्रति। कश्चित् तथा भवेत्, व्युत्पत्तिवैचित्र्यात् नैयायिकाः वदन्ति खलु, तद्वत् वासनावैचित्र्येण शिष्यः कश्चित् भवेत्, शिष्यं प्रति उपन्यसितुं शक्यं। शिष्यस्तु वासनावैचित्र्येण कश्चित् तादृशो लभ्यते। नेह नानास्ति किञ्चन इति श्रुतेस्तात्पर्ये सः विवदते। तत्र ज्ञाननिवर्त्यत्वं प्रपञ्चे अस्ति इत्यत्र तस्य विवादो नास्ति इति मन्यतां कश्चित्। वासनावैचित्र्येण प्रपञ्चे ज्ञाननिवर्त्यत्वं कश्चित् अङ्गीकरोति, प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वं नाङ्गीकरोति इति मन्यतां शिष्यः, तं प्रति अवश्यम् उपन्यस्यतां हेतुत्वेन। एवञ्च एतावदेव, यः तव पुरतः प्रतिपक्षी अस्ति तस्य सम्मतः धर्मः हेतुत्वेन वक्तव्यः। एवञ्च ज्ञाननिवर्त्यत्वादीनां स्वरूपाणाम् उभयवादिसम्मतत्वं नास्ति इति कृत्वा ते हेतुत्वेन न प्रयुज्यन्ते इत्येव। दृश्यत्वादीनां तु दृश्यत्वं जडत्वम् इत्यादि धर्माणां च को विशेषः इत्युक्ते दृश्यत्वं प्रपञ्चे वर्तते। दृश्यत्वं नाम अत्यन्तं सरलं ज्ञानविषयत्वं, शब्दातिरिक्तज्ञानविषयत्वम् इत्यादिकं किम् एवं खलु, शब्दातिरिक्तज्ञानमिति न, वृत्तिविषयत्वं, शब्दाजन्यवृत्तिविषयत्वम् इति किमपि वक्तव्यं। दृश्यत्वस्वरूपाणि निरूपितानि, तत् यत् किञ्चित् स्वरूपं निर्दिश्यते, यः कोऽपि परिष्कारः क्रियते तद् एकवारं पुनः पर्यालोचयन्तु। इदं स्वरूपं पक्षे वर्तते इत्यत्र पूर्वपक्षिणः अवश्यं विवादो न भवति, अत एव सः हेतुत्वेन उक्तः दृश्यत्वादिति। मया पाठकाले एव उक्तं, दृश्यत्वम् इति हेतुः कथं मिथ्यात्वं साधयिष्यति इत्यस्य निरूपणं मया कृतमेव, सामान्यतः कृतम्। इत्युक्ते दृग्दृश्यसम्बन्धानुपपत्तितर्कम् उक्त्वैव दृश्यत्वहेतोः साध्यसाधकत्वम् अस्माभिः समर्थनीयं। दृश्यत्वम् इति केवलं पक्षे विद्यमानः कश्चित् धर्मः निर्दिष्टः इत्येव। पश्यन्तु, हेतुस्वरूपं निर्देष्टुं तावदेव अपेक्षते, हेतोः स्वरूपं निर्देष्टुं पक्षे विद्यते, दृष्टान्ते च विद्यते, विपक्षे न विद्यते। तादृशः यः कोऽपि धर्मः भवता अन्विष्यतां हेतुर्भवति। द्रव्यत्वम् इत्युक्ते न भवति, अतः ब्रह्मण्यपि अस्ति इति कश्चित् मन्यते इति मन्यतां, तर्हि मास्तु। ब्रह्मणि द्रव्यत्वं नास्ति इति भवता साधयितुं शक्यते चेत् निर्दिश्यतां द्रव्यत्वादिति, पर्याप्तं। ज्ञातं खलु, द्रव्यत्वं ब्रह्मणि नास्ति, असति च नास्ति, प्रपञ्चे सर्वत्र वर्तते इति यदि मन्यते तर्हि निर्दिश्यतां। गुणोऽपि पक्षे प्रविष्टः, तत्र द्रव्यत्वं नास्ति इति परशङ्केत, मास्तु एवं क्रियतां।
द्रव्याणि सर्वाणि पक्षीकृत्य द्रव्यत्वादिति हेतुं प्रयुज्यतां, हेतुः प्रयुज्यतां, चिन्ता नास्ति इति वदामि। द्रव्यत्वात् कथं मिथ्यात्वं सिद्ध्यति इति आश्चर्यं न प्रकटनीयं। द्रव्यत्वात् न सिद्ध्यति, द्रव्यत्वात् सिद्ध्यति इत्युक्ते कोऽर्थः? तर्काः वर्तन्ते, तर्कबलादेव सर्वं सिद्ध्यति, न तु केवलं हेतुस्वरूपं तत्र अस्ति सर्वं साधितमिति न। हेतुस्वरूपं यदा निर्दिश्यते तदा एतावानेव नियमः। सः पक्षे भवेत्, दृष्टान्ते भवेत्, विपक्षे न भवेत्, तावदेव। साध्यस्वरूपनिर्देशकाले अपि एतावानेव नियमः। तत् साध्यस्वरूपम् अन्यत्र प्रसिद्धं स्यात्, पक्षे न प्रसिद्धं स्यात्, तस्य पक्षे समन्वयकाले भवदभिमतं सिद्ध्येत्, तावदेव। एतावदेव अस्ति। तादृशः धर्मः यः कोऽपि निर्दिश्यतां सः हेतुर्भवति, साध्यं भवति। एवञ्च साध्यस्य हेतोश्च निर्देशे न कोऽपि विशेषः, एतावदेव तत्र चिन्तनीयमस्ति। जडत्वं प्रपञ्चे अस्ति इति, जडत्वमस्ति कृत्वा मिथ्या इति कथम् इति वक्तव्यं, नोक्तम् एतावता। जडत्वात् कथं मिथ्या भवति इत्यस्य प्रश्नस्य उत्तरम् एतावता नैव निरूपितम् अस्माभिः। अग्रे तर्कप्रकरणेषु सर्वं निरूप्यते इत्येवं एतावता अहम् उपसंहर्तुम् इच्छामि। मिथ्यात्वानुमानं नाम यथावत् दृश्यमानं यत् स्वरूपं तस्य स्वरूपं परिचितम् एतावता, तावता मिथ्यात्वसिद्ध्यर्थम् अपेक्षितं सर्वम् अस्माभिः उक्तम् इति नास्ति। प्रयाणाय यानं सज्जीकृतं, तावदेव। इमं प्रयोगं पुरतः प्रतिपक्षिणां पुरतः सत्यत्ववादिनां पुरतः विवादाय यः गच्छति मिथ्यात्ववादी, तेन तत् पुरतः उपस्थापयितुं योग्यः परार्थानुमानप्रयोगः कः इति पृष्टे विमतं मिथ्या दृश्यत्वात् अथवा जडत्वात् अथवा परिच्छिन्नत्वात्। किं तत् परिच्छिन्नत्वं, किं तत् जडत्वम् इति उक्तम्। एतावदेव ग्रन्थस्य गतिः जाता अस्ति। तस्मात् अन्यत् सर्वं ये अग्रे पठन्ति तैरेव अस्य ग्रन्थस्य गतिः ज्ञातुं शक्यते। मिथ्यात्ववादस्य आन्तरं गाम्भीर्यं तदा एव ज्ञातुं शक्यते, केवलं पक्षस्वरूपदर्शनेन वा हेतुस्वरूपदर्शनेन वा न तथा किमपि अवगन्तुं शक्यते इत्येवम् अग्रेपि अस्य ग्रन्थस्य अनुसन्धानाय सर्वे जिज्ञासवः प्रवर्तन्ताम् इति सर्वान् सम्प्रार्थ्य इत्येव वक्तव्यं। सम्प्रार्थ्य इत्येव वक्तव्यं, यतोहि अस्माकं मनः व्यस्तं वर्तते इतस्ततः एतादृशेषु सिद्धान्तेषु तथा स्वरसतः आकृष्टं न स्यात्। तथापि अस्माकं विचारपरम्परा रक्षणीया इत्येतदर्थमेव यत्नः महान् अस्माभिः कार्यः इत्यनया धिया वा एतादृशविचारप्रक्रियायाः रक्षणार्थं सर्वेषां सन्नद्धता अपेक्षते इत्येतावन्मात्रम् उक्त्वा अत्र इमं विचारम् उपसंहरामि। श्रीगुरुभ्यो नमः। ओं तत्सत्। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते